निमज्जदुन्मज्ज मनुष्यवेणी त्रयोदयो भाग्यविवेकवेणी विमुक्तजन्मा विभवैकवेणी श्रीमत्प्रयागे जयति त्रिवेणी सौन्दर्यवेणी सुरसार्धवेणी माधुर्यवेणी महनीयवेणी रत्नैकवेणी रमणीयवेणी श्रीमत्प्रयागे जयति त्रिवेणी। अयि मे प्रेयांसः सखायः महादानैर्ध्यानैर्बहुविधवितानैरपि च घोराभिः सुविमलतपोराशिभिरपि न लभ्यं पुण्यं तीर्थराजप्रयागे सकलसुरसंसेव्य सलिले समवाप्य गंगा यमुना सरस्वत्याः त्रिवेणी संगमे लहरी लीला कलकलेन प्रभाते स्नातीनां कृत्स्नां बन्धुजनानां च अस्मिन् कार्यक्रमे अहं निधि झाः प्रणति पुरस्सरं स्वागतं व्याचष्टे। सम्प्रति कार्यक्रमारम्भे महाकुम्भस्नान माहात्म्यं प्रकटय्य अस्मान् तोषयति अस्मदीया सहयोगिनी निधिः तिवारी। कुम्भ परम्परा पुण्ये आस्थायुते भारतवर्षे वैदिककालादेव अनवरतरूपेण प्रवाहमाना वर्तते। कुम्भानुष्ठानम् अमृतस्नानस्य अद्वितीयं शुभकरं मोक्षप्रदायकं च पर्व विद्यते। इदं हि पर्व कुम्भपर्व हरिद्वार उज्जैन प्रयागराज नासिकेषु प्रतिष्ठितम्। विद्वद्मनीषिभिः कुम्भस्य तात्पर्यं पुरुषार्थचतुष्टयमिति प्रोक्तम्, अर्थात् धर्मार्थ काममोक्षाणां प्राप्तिः। महाकुम्भस्य पवित्रावसरे पतितपावनी भगवती भागीरथी गङ्गानद्याः जलावगाहनेन 1,000 अश्वमेधयज्ञानां 100 वाजपेययज्ञानां 1,00,000 यावच्च भूमेः परिक्रमायाः पुण्यफलं मिलन्ति। यथोक्तं वर्तते अश्वमेधसहस्राणि वाजपेयशतानि च लक्षप्रदक्षिणा भूमेः कुम्भस्नानेन तत्फलम्। अग्रे च तीर्थराजे प्रयागराजे त्रिवेण्यां संगमे स्नानमहिमा एतादृशी वर्तते यत् सीतासीते तु यत् स्नानं माघमासे युधिष्ठिर न तेषां पुनरावृत्तिः कल्पकोटिशतैरपि। अर्थात् कुम्भसमये माघमासे तीर्थराज प्रयागे गंगा यमुना सरस्वती नदीनां संगमे यः मनुष्यः स्नानं करोतीति तावत् सः शतकल्पानि यावत् जन्मादिबन्धनचक्रे नैव प्रविशति। एतावदस्ति महाकुम्भस्य स्नानस्य महिमा। धन्यवादः। भोः श्रोतारः, समग्रस्य विश्वस्य वार्तां सम्प्रतिं श्रावयति सुषमा कुमारी। संसदः आय-व्यय-पत्रक प्रस्तुतीकरणात् प्राक् प्रशासनेन नवदिल्ल्यां सर्वदलीयोपवेशनम् आकारितम्। सत्रमिदं शनिवासरं प्रारब्धं जातम्। प्रधानमन्त्री नरेन्द्र मोदी भणितवान् यत् राष्ट्रिय खनिज मिशन इत्यभियाने केन्द्रीय मन्त्रिमण्डलस्य निर्णयः देशे उच्च प्रविधि स्वच्छोर्जा रक्षा अन्ये प्रमुखोद्योगाश्च वर्धिष्यन्ति। उत्तरप्रदेशे मुख्य सचिवाः आरक्षि महानिदेशकाः च प्रयागराज महाकुम्भ महोत्सवे सुरक्षा व्यवस्थायाः समीक्षां विधास्यन्ति। सम्प्रति ज्ञान विज्ञानमिति प्रभागः आरभ्यते। विदन्त्येव सर्वे यत् अत्र कश्चित् विपश्चित् स्व अनुभवेन ज्ञान सञ्चिकया च अस्मभ्यं मार्गदर्शनं विदधाति। अद्य अस्माभिः साकम् अस्मिन् ज्ञान विज्ञान इत्याख्ये साक्षात्कार प्रभागे उपस्थितो वर्तते डॉक्टर पंकज झाः महाभागः। असौ प्रसिद्धः संस्कृत कविः, लेखकः, सम्पादकः, हिन्दी चलचित्र गीतानां संस्कृत अनुवादकः, शिक्षकश्च वर्तते। साक्षात्कारं च अमुना साकं साधयति अस्मदीय सहयोगी डॉक्टर युवराजः भट्टराई। नमो नमः प्रिय श्रोतारः। अद्यतन संस्कृत साप्ताहिकीति कार्यक्रमे सम्भाषणार्थम् उपस्थितः विशिष्टः अतिथिरस्ति संस्कृत काव्यलेखन व्युत्पन्नः सर्वश्लाघ्यचरितः नैक संस्कृत कार्यक्रमाणां शोभावर्धकः पङ्कज झा महोदयः। कविवर भूयो भूयो नमो वाकं स्वागतं च व्याहरामि संस्कृत साप्ताहिकी कार्यक्रमे भवतः। नितरां मोदे
कविवर भवतः मित्रवरस्य आकाशवाण्याश्च अभिनन्दनं करोमि। अस्तु महोदय, भवान् खलु संस्कृतयुवकवि, अतोऽहं ज्ञातुमिहे यत् भवतः कविरूपेण प्रतिष्ठायां प्रमुख प्रेरणाभूताः के सन्ति। शोभनः प्रश्नः कृतः भवता। मदीयरचनायाः पृष्ठभूमौ सर्वप्रथमं वाचिक आधारस्तम्भरूपाः मम संस्कृतसम्भाषणस्य वाचिक आधारस्तम्भरूपाः प्रोफेसर् डॉक्टर अरविन्द कुमार तिवारी महोदयः एवम् अथ च श्लोकरचनायाः स्तम्भरूपायमाणाः डॉक्टर नरेन्द्र कुमार ठक्कुर महोदयः अथ च मम काव्यशास्त्रस्य व्याकरणशास्त्रस्य च यत्र अहं 5 वर्षाणि उषित्वा येषां सन्निधाने सर्वं ग्रन्थादिकं तत्र अपठं तत्र अस्मद्गुरुचरणाः प्रातस्मरणीयाः प्रोफेसर् डॉक्टर विष्णुकान्त झा वर्याः सन्ति। एवम् अस्तु आचार्य, इमे खलु भवतां प्रेरणाभूताः आसन्। महोदय, भवतः रचनायां सङ्गीतस्य भूरि प्रभावः दृश्यते। अस्य का विशेषता वर्तते उत वा किं कारणं विद्यते, तद्विषये किमपि प्रतिपाद्यताम्। अहं बाल्यकाले तत्र सामवेदम् अधीतवान्। एवं जी, तु मासद्वयमेव अधीतवान्, परन्तु सामवेद अध्ययनक्रमेव एवं मम कण्ठे कश्चन तादृशः स्वरः आयातः, एवं येन कारणेन यथा कथञ्चिदपि अहं किमपि रचयामि वदामि वा तत्र स्वरयुक्तः भवति। सत्यं। तत्र प्रोफेसर् जयप्रकाश द्विवेदी महाभागाः मम सामवेदाचार्याः सन्ति। तेषां सन्निधाने उषित्वा अहं सर्वम् अध्ययनं कृतवान्। तु तदा आरभ्य इदानीं यावत् यत्किमपि वदामि यत्किमपि करोमि तु तत्र स्वरः आयाति एव। सङ्गीतस्य प्रभावः, सामवेद खलु सङ्गीतस्य मूलमपि वर्तते न इति कृत्वा। अस्तु पङ्कज महोदय, काव्यलेखनस्य प्रारम्भिकसमये भवतः स्पर्धा कैः समकालिकैः संस्कृतकविभिः अवर्तत उत वा अयं प्रश्नः एवं स्वीक्रियताम् यत् भवतां समकालिकरचनाकाराणां मध्ये कीदृशं वातावरणम् अस्ति। तत्र तु प्रारम्भिककाले सतीर्थ्याः एव आसन्। एवं तत्र एवं भूताः तु कवयः न आसन् यैः सह मम काचित् स्पर्धा तत्र अवर्तत इति। छात्रावस्थायां तु सतीर्थ्याः एव आसन् यैः सह मिलित्वा छन्दसां तत्र अभ्यासक्रमे रचनां करोमि स्म। पुनः अत्रैव दिल्ली संस्कृत अकादम्याः आयोज्यते स्म अखिल भारतीय नवोदित कवि प्रतियोगिता। एवं एवं तस्यै प्रतियोगितायै स्वकीयां रचनां प्रेषयामि स्म। एवं तु कदाचित् तत्र सङ्ग्रहणं भवति स्म, कदाचित् एवमपि भवति स्म। तु प्रायः वर्षत्रयं चयनं न जातम्। एवं वर्षत्रयानन्तरं प्रायः 2008 वर्षे मम प्रथमं चयनं जातं। तु तथा आरभ्य इदानीं पर्यन्तमपि प्रचलति। इदानीं तु अस्तु, भवन्तः खलु समेषु काव्यगोष्ठीषु काव्यसम्मेलनेषु भवन्ति एव। अस्तु महोदय, एकदा तु भवता तत्र हिन्दी चलच्चित्रस्य गीतस्य धीरे धीरे मेरी जिन्दगी में आना इत्यस्य संस्कृतानुवादं यथायथं सम्यक् गीत्वा भृशं लोकप्रियता प्राप्ता आसीत्। तद्विषये किमपि प्रतिपाद्यताम्। जी, श्री वैद्यनाथ संस्कृत पुस्तकालयः वर्तते झारखण्ड प्रदेशान्तर्गत देवघर मण्डलान्तर्गते एव। एवं तत्र अहं ग्रीष्मावकाशे संस्कृत सम्भाषण शिबिरं चालयामि। एवं तु तत्र यदा पाठयामि स्म तु एकदा एकेन बालकेन उक्तं यत् केवलं या कुन्देन्दु तुषारहार धवला सदृशानि एव पद्यानि संस्कृतमयानि सन्ति वा, संस्कृते इतोपि किमपि वर्तते वा। तु अहम् अपृच्छं कीदृशं संस्कृतम् इच्छति भवान्। तु सः अवदत् तत्र किञ्चित् नावीन्यं भवेत्। एवं तु कीदृक् नावीन्यं। तु तदा एतद् गीतं प्रचलत् आसीत्। एवं धीरे धीरे से मेरी जिन्दगी में आना हनी सिंह इत्यस्य। तो तस्मिन् रैप् अपि आसीत्। तु उक्तवान् एतादृशानां तत्र चलच्चित्रगीतानां यदि संस्कृतानुवादो भवेत्, संस्कृते एतादृशं गीतम् आगच्छेत् तो अहं मन्ये यत् संस्कृते नावीन्यम् अस्ति इति। तो अहम् उक्तवान् यदि स्मरति चेत् तु गीतं गायतु। स गीतवान्। तदनन्तरं 12 मिनिटाभ्यन्तरे एव तस्य अनुवादं कृतवान्। पुनः रैप् तस्य स्मरणं नासीत्। अग्रिमे दिने रैप् इति श्रावितवान्। तु रैप् इत्यस्यापि मिनिटत्रयेण तत् कृतवान्। पुनः यूट्यूब् माध्यमेन, तत्र इन्स्टाग्राम् माध्यमेन, पुनः वाट्सप् माध्यमेन, तत्र सोशल् मीडिया प्रसारमाध्यमेन बहु तस्य लोकप्रियता अतीव आसीत्। न केवलं गीतस्य एव अपि तु गीतेन संस्कृतस्य अपि मन्ये पुनरुज्जीवनं कृतमिति। तत्र अल्पमात्रायामेव स्यात्, परम् एकं यद् भवति भाष्यमाणं स्वरूपं तद्विषये। संस्कृते नावीन्यं नास्ति इति मनसि निधाय केचन जनाः चलन्ति। तु तेषां जनानां कृते एतद् उत्तरमासीत्। तत्र किमपि श्राव्यतां ततः
प्रतिपलं मम संस्मरणं स्मरणे मात्रं त्वं हृदयस्य मां वार्तां कथयान्यहं कम् तव मम तव एक प्राणः किं कुर्याम् भ्रमाणि नित्यानि गायानि लेखानि तव कृते किं कुर्याम् शनैः मम जीवने आगच्छ धीरे धीरे से दिल को चुराना। बहु शोभनम्। अनेनापि संस्कृतस्य खलु लोकप्रियतावर्धनं जातमासीत्। अस्तु पङ्कजवर्य, सम्प्रति भवान् नैकेषां पुस्तकानां पत्रिकाणां च सम्पादने निरतोऽस्ति। सम्पादनस्य कमपि रोचकं प्रसङ्गं श्रावयतु तावत्। रोचकं प्रसङ्गम् एतावदेव यत् अनेन तत्र सम्पादनकार्येण मम इदानीं किं कोशः वर्धते। एवं पुनः मम वाचिकाद्यगुरुः तत्र डॉक्टर अरविंद कुमार तिवारी वर्यः यैः सह मम सम्पर्कः तत्र पिहितः आसीत्। एवं प्रायः 15 वर्षाणि यावत्। ओ एवं। तो 15 वर्षाणि यावत् यदा एतद् गीतं प्रचलितं तदा केनचित् माध्यमेन मम दूरभाषक्रमाङ्कः तेषां पार्श्वे आगतः। तैः दूरभाषक्रमेण तत्र आकारितोऽहं। तु तदा दूरभाषमाध्यमेन नैव अस्माकं सम्पर्कः सञ्जातः। तदारभ्य इदानीं पर्यन्तं प्रायः 2007-तमवर्षादारभ्य इदानीं पर्यन्तं ते प्रेरणाभूताः एव सञ्जाताः। पुनः पत्रिकाणां तत्र विभिन्न नवीन अङ्कानां यथा अयनम् इति कृत्वा शारदायनं, रघुनाथायनम्, इदानीं महाकुम्भायनम् आगच्छति, हास्यायनम् आगमिष्यति, एतादृशं बहु किमपि आगच्छति। तु तेषां सन्निधाने स्थित्वा इदानीं तस्मिन् कार्ये निरतः अस्मि। अस्तु महोदय, अद्यतनसमये संस्कृतसाहित्यस्य यादृशी उपेक्षा जायते। एतत् साहित्यं केवलं विद्यालयेषु, विश्वविद्यालयेषु, अकादमीषु एव अल्परूपेण सीमितं जातम् अस्ति इति प्रतीयते। एतत् सर्वं निभाल्य भवान् संस्कृत अध्यापकत्वेन, कवित्वेन, सम्पादकत्वेन च किम् अनुभवति? अहम् एतदेव अनुभवामि। इदानीं किम् अस्ति, पठनं बहु अल्पं जातम्। एवं। पठनम् इच्छन्ति एव न जनाः। एवं। तत्र केवलम् अल्पेनैव माध्यमेन कथम् अहम् अग्रे आगच्छेयम् इत्यस्मिन् तत्र क्रमे एव तेषां ध्यानं भवति। एवं। तु अत्र किं केवलं विश्वविद्यालयेषु, अकादमीषु, पुस्तकालयेषु वा यादृशम् अध्ययनं सीमितं जातं, तस्य सीम्नः पारे तत्र गच्छेयुः जनाः। एतदर्थं नावीन्येन, यथा गीतेन, यथा नवीन तत्र छन्दसा, यथा गलज्जलिका, गजल् इति भवति, तादृक् किमपि अत्रापि तत्र आनयामश्चेत् तु नूनमेव अग्रे वयं वर्धिष्यामः इति। अस्तु महोदय, संस्कृतभाषा साहित्यस्य अध्ययने भवान् विशेषं बलं ददाति। यथा अधुनैव भवद्भिः प्रोक्तं, पठने अस्माकं रुचिः अल्पा जाता अस्ति, केनापि माध्यमेन पल्लवग्राहि पाण्डित्येन वयम् अग्रे गच्छामः इति चिन्तयामः। तर्हि उत्तमकाव्यरचनार्थं प्राचीनसंस्कृतसाहित्य अध्ययनम् अनिवार्यं कथम्? अद्यत्वे विशेषतः युववर्गः संस्कृतसाहित्यस्य तथाविधं योजनं नैव इच्छति, यथाविधं पुरातनपीठिकायाः जनाः संयुक्ताः आसन्। किम् अद्यतनरचनाः तादृश्यो बलवत्यो न सन्ति? बलवत्यः तु सन्ति एव। किमस्ति, पातञ्जलमहाभाष्ये उक्तं वर्तते, वेदम् अधीत्य त्वरिता वक्तारो भवन्ति। एवं। तो यथा बालकाः वटुकाश्च वेदमेव किञ्चित् स्वल्पम् अधीत्य त्वरिता वक्तारः एतस्मादेव, यतोहि मन्त्राणां तत्र अनुसन्धानं भवति तेषां काये, तु तत्र त्वरिता वक्तारः भवन्ति। तादृगेव इदानीं यूट्यूब् माध्यमेन वा सोशल मीडिया माध्यमेन यत्किमपि प्रचलति, सर्वे जानन्ति एव। तन्माध्यमेन जनाः, बालकाः, पठन्तः एव बालकाः इच्छन्ति यत् मम नाम तत्र यथा आचार्याणां तत्र रमाकान्तशुक्लवर्याणाम् अस्ति, यथा तत्र स्थापिताचार्याणां वर्तते, यथा यशांसि, तथा मम अपि भवेदिति। तो इति धिया यदि कार्यं कुर्वन्ति तदा एतेषां पठनं न भवति। बलवत्यः तदा एव रचनाः भविष्यन्ति यदा पुरातन तत्र पाठ्यक्रमे अनुगतानां ग्रन्थानाम् अध्ययनं सम्यक्तया भवेत्। सत्यं। गुरूणां सन्निधाने उषित्वा ग्रन्थानाम् एकैकशः पङ्क्तीनां तत्र परिशीलनं भवेत्। अस्तु। तदा एव एतादृशं किमपि कार्यं भवितुम् अर्हति। अस्तु, तर्हि भवताम् अधुनापि अत्र बलं भवद्भिः दीयते यत् पठनमेव कुर्वन्तु इति संस्कृतस्य। महोदय, भवता सम्भाषणार्थं नैजः समयः कल्पितः, एतदर्थं भवते भूयांशो धन्यवादः। पुनः सौभाग्यं चेत् दर्शनम् अवश्यं भविष्यति इति कामयामानो विरमामि, प्रणमामि च। नूनं भविष्यति एव महोदयः। भवते युवकवये, मित्रमणये
आकाशवाणी दलाय श्रोतृजनेभ्यः च सन्तु मे शिवकामाः। वर्धन्तां संस्कृतकार्यक्रमस्य श्रोतारः, अभिवर्धन्तां संस्कृतभाषाभाषिणो जनाः। नमो नमः। धन्यवादाः। अधुना वयं संस्कृत दिग्दर्शन प्रभागे वर्तामहे। विदितमेव यत् संस्कृत भाषा अति प्राचीनतमा परम्परा च। इयं हि भाषा प्रतियुगं नवनवमात्मानं प्रस्फुरति समाविष्करोति च इत्यतः सदैव अत्र नूतनाः विचाराः विद्यन्ते एव। संस्कृत जगति जातानि कृत्स्नानि कार्याणि अत्र कथयामि। अस्माद् वर्षात् आरभ्य संसदि संस्कृत भाषायामपि युगपद् भाषान्तरणम् आरभते, यत् पूर्वं केवलं 10 भाषासु भवति स्म। संस्कृत भाषा संवर्धनाय पोषणाय च प्रयासोऽयं श्लाघनीयः। वर्षस्यास्य अर्थसंकल्पना सत्रं संस्कृत भाषायां ये संस्कृतानुरागिणः श्रोतुकामाः सन्ति ते संसद् दूरदर्शन वाहिन्यां श्रोतुं प्रभवन्ति। बालाः सर्वदा सरलस्वान्ताः नूतन विचारोन्मुखाः भवन्ति। अतः संस्कृत भाषायां रुचेः ज्ञानस्य च संवर्धनाय बालमनोहारीभिः प्रहेलिकाभिः उपस्थिता विद्यते निधिः तिवारी। प्रियाः बालाः, अद्य अहं प्रहेलिकाद्वयं भवद्भिः पृच्छामि। तावत् वदतु। रेफ आदौ मकारोऽन्ते वाल्मीकिर्यस्य गायकः, सर्वश्रेष्ठं यस्य राज्यं वद कोऽसौ जनप्रियः। वदतु। आम्, सम्यक्, सः श्रीरामः। अपरत्र द्वितीया प्रहेलिका अस्ति। मेघश्यामोऽस्मि नो कृष्णो, महाकायो न पर्वतः, बलिष्ठोऽस्मि न भीमोऽस्मि, कोऽस्म्यहं नासिकाकरः। वदतु बालाः, सः कः? अस्तु, अहं वदामि। सः गजः। अस्तु बालाः, पुनर्मिलामः। धन्यवादाः। नमो नमः। इदानीं संस्कृतजनन्याः सेवार्थं भाषाज्ञानमेव प्राथमिकं सोपानमिति विचिन्त्य संस्कृत हिन्दी राजस्थानी भाषानुवादैः अत्र स्वम् उपस्थापयति मुदिता वेतालः। प्रथमं वाक्यमस्ति। आयुर्वेदः प्राचीनतमा भारतीया चिकित्सा पद्धतिः विद्यते। पहला वाक्य है आयुर्वेद प्राचीनतम भारतीय चिकित्सा पद्धति है। राजस्थानी में आयुर्वेद भारतरी पुरानी चिकित्सा पद्धति है। द्वितीयं वाक्यमस्ति आचार्यौ चरक सुश्रुतौ प्रसिद्धौ आयुर्वेद वैद्यौ आस्ताम। दूसरा वाक्य है आचार्य चरक और सुश्रुत आयुर्वेद के प्रसिद्ध वैद्य थे। राजस्थानी में इनरा प्रसिद्ध वैद्य आचार्य चरक और सुश्रुत हा। तृतीयं वाक्यमस्ति आचार्यः सुश्रुतः शल्य चिकित्सायाः प्रवर्तको विद्यते। तीसरा वाक्य है आचार्य सुश्रुत शल्य चिकित्सा के जनक कहलाते हैं। राजस्थानी में आचार्य सुश्रुत शल्य चिकित्सारा जनकः। प्रेयांसाः मे आवकाः विविद्मो वयं वागव्यापारस्यास्य चरमे क्षणे अतीव बृहदाकारे परितो खण्डमण्डले चमत्कृतीन्द्रागारे तपोक्षेत्रे भारते श्रीमत्प्रयागे शुम्भमाने महाकुम्भे भक्ताभयत्राण सुबद्ध सलिले निमज्जदुन्मज्जनेन मनुष्यकृत पापानि क्षीयन्ते। रोगं क्षोकं तापं पापं हरति च तज्जलं कुमति कलापञ्च। त्रिभुवनसारे वसुधाहारे तीर्थोदकं गतिः खलु संसारे। अस्मिन् पुण्ये अहनि समेऽपि पुवि क्षीरन् इति कामये। अस्य कार्यक्रमस्य विषये तत्र भवतां प्रतिपुष्टिः अस्मभ्यं प्रोत्साहकः भवति। अतः nsdsanskrit@gmail.com संकेते स्वाभिप्रायं प्रकटय्य अस्मान् उपकुर्वन्तु इति ब्रुवाणा पुनः नूतनाङ्के नूतनांशैः मेलनं विज्ञापयति। पुनरपि धन्यता कुसुमानि आविष्कुर्वति अहं निधि झाः विरमामि। जयतु संस्कृतं, जयतु भारतम्।